चन्द्रश्रीपति देवताभ्यो पार्वती पूजाभ्यो नमो नमः। ओम अम्बे अम्बिका विष्णुमुटाभ्यां मुखं तेजनायच्च भरताय भुट्टाधिपतिस्य मध्यभावसितस्य धन्यभिराधिपतिस्य धन्यकर्ताधिपतिस्य तद्य देवमानाधिपतिस्य धन्यभिराधिपतिस्य लक्ष्मी पूजाधिपतिस्य धन्यपतिस्य सावित्र्याधिपतिस्य पार्वतीभ्यो मुक्त कुन्दवाद गौरी अनाधिपतिस्य मुखतभ्यो रत्नजताकन्तभ्यो दशे अत्र धनदस्य पुष्पाधिपतिस्य धन्य अख्यात चन्द्रभारण केन्द्रपतिस्य नाना प्रकारभ्यो कुर्माधिपतिस्य देवदत्तस्य सर्वपिताधिपतिस्य सर्वपिताधिपतिस्य मनोगृहाधिपतिभ्यो सन्तोष भीमराजस्य अम्ब अम्बिका अम्बिकाधिपतिभ्यो कनिष्ठाधिपतिस्य सुभद्राभ्यातभ्यो पञ्चदेवताधिपतिस्य ओम ब्रह्मादिशिः ब्रह्माधिपतिस्य महेश्वरदेवतभ्यो तमेवदेश्य पार्वतीदेवीपतिभ्यो अत्रागछाधिपतिस्य आगच्छतभ्यो भरताधिपतिस्य तमेवदेश्य अख्यात अख्याताधिपतिः तमेवदेश्य पादे पदमेदेश्य कुमार मोटो अन्यपतिस्य पार्वती आधिपतिस्य पार्वती आगच्छ पार्वती हाटवतभ्यो पार्वती देवतापतिभ्यो पूजित विनियोगाधिपतिस्य पञ्चदेवताधिपतिभ्यो पुनः पुष्पाधिपतिस्य कलशाधिपतिः तमेव सन्तोषभ्यादत्त भरताधिपतिस्य भरताधिपतिस्य पार्वती देवदेश्य यापतिस्य पुष्प पुष्प हाधिपतिस्य हरिहाधिपतिस्य पार्वतीदेवदेश्य कुशाधिपतिस्य अख्याताधिपतिभ्यो पार्वतीभ्योदाधिपतिस्य तम्यादिस्य गन्धबन्धाधिपतिस्य गन्धदेवताधिपतिभ्यो गन्धस्वः पार्वतीदेवी अधिपतितमेदिश्य ओम दीपा दीपाधिपतिभ्यो दीपाधिपतिस्य तम्याधिपतिस्य पार्वतीदेवीभ्यो अमृत नैवेद्याधिपतिस्य अमृत नैवेद्याधिपति अमृत नैवेद्याधिपतिस्य अत्र विवदेभ्यो नमः सर्वकराधिपतिस्य सर्वसन्तोषाधिपतिस्य नमामि लक्ष्मीनारायण। राम राम।